भ्रुविक्षेपकटाक्षवी क्षणलसंस्तसक्तकर्णोत्पलम् स्निग्धं बिम्बफलाधरम् प्रहसितं नीलालकालङ्कृतम् वन्दे याजुषवेदघोषजनकम् वक्त्रं हरस्योत्तरम् संवर्ताग्नितटिप्रतप्तकनक प्रस्पर्धितेजोमयम् गम्भीरध्वनि सामवेदजनकम् ताम्राधरं सुन्दरम् अर्धेन्दुन्द्युतिबालपिङ्गलजटाभारप्रबद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितम् पूर्वं मुखं शूलिनः कालाभ्रभ्रम्राजानद्युतिनिभं व्यावृत्तपिङ्गेक्षणम् कार्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लन्दष्टाङ्कुरम् सर्पप्रोत्कपालशुक्तिसकलव्याकिरणसच्छेखरम् वन्दे दक्षिणमीश्वरस्य वन्दनं चाथर्ववेदोदयम् व्यक्ताव्यक्तनिरूपितं च परं षट्त्रिशतत्वाधिकम् तस्मादुत्तरत्वमक्षरमिति ध्येयं सदा योगिभिः
सुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रं राजानद्यूतिनिभं व्यावृत्तपिङ्गेक्षणं कार्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लन्दष्टाङ्कुरम् सर्पप्रोत्कपालशुक्तिसकलव्याकिरणसच्छेखरं वन्दे दक्षिणमीश्वरस्य वन्दनं चाथर्ववेदोदयम् व्यक्ताव्यक्तनिरूपितं च परं शतत्रिशतत्वाधिकं तस्मादुत्तरत्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारदि समस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं
गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीडन्ति नन्दनवने सह लोकपालैः प्रालेयचालमिन्दुं कुन्दफलम्
वन्दे सिद्धसुरासुरेन्द्रनमितम् पूर्वं मुखं शूलिनः कालाभ्रभ्रं राजानद्युतिनिभं व्यावृत्तपिङ्गेक्षणं कार्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लन्दष्टाङ्कुरम् सर्पप्रोत्कपालशुक्तिसकलव्याकिरणसच्छेखरं वन्दे दक्षिणमीश्वरस्य वन्दनं चाथर्ववेदोदयम् व्यक्ताव्यक्तनिरूपितं च परं षट्त्रिशतत्वाधिकम् तस्मादुत्तरत्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारदि समस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वन्दनं खव्यापि तेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीडन्ति नन्दनवने सह लोकपालैः प्रालेयचालमिन्दुं कुन्दफलं
क्षणलसंस्तसक्तकर्णोत्पलम् स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेददोषजनकम् वक्त्रं हरस्योत्तरं संवर्ताग्नितटिप्रतप्तकनक प्रस्पर्धितेजोमयम् गम्भीरध्वनि सामवेदजनकम् ताम्राधरं सुन्दरम् अर्धेन्दुन्द्युतिबालपिङ्गलजटाभारप्रबद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रं राजानद्युतिनिभं व्यावृत्तपिङ्गेक्षणं कार्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लन्दष्टाङ्कुरम् सर्पप्रोत्कपालशुक्तिसकलव्याकिरणसच्छेखरं वन्दे दक्षिणमीश्वरस्य वन्दनं चाथर्ववेदोदयम् व्यक्ताव्यक्तनिरूपितं च परं षट्त्रिशतत्वाधिकम् तस्मादुत्तरत्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारदि समस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वन्दनं खव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीडन्ति नन्दनवने सह लोकपालैः प्रालेयचालमिन्दुं कुन्दफलम् गोक्षीरफेनाप्रभं भस्माभ्यङ्गमनङ्गदेहदहनज्वालावलीलोचनं विष्णुब्रह्मा मुरुद्रणार्चितपदं ऋग्वेदनादोदयं वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुं कण्ठस्थलं भ्रुविक्षेप
निरूपितं च परं षट्त्रिशतत्वाधिकम् तस्मादुत्तरत्वमक्षरमिति ध्येयं सदा योगिभिः। ओङ्कारदि समस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वन्दनं खव्यापि तेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीडन्ति नन्दनवने सह लोकपालैः। प्रालेयचालमिन्दुं कुन्दफलं गोकुलमण्डलं
क्षणलसंस्तसक्तकर्णोत्पलम् स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेददोषजनकम् वक्त्रं हरस्योत्तरम्
वन्दन्ति